ओम श्री गणेशाय नमः। अथ श्री गणेशावतार स्तोत्र। आंगिरस उवाच अनंता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधासुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च विमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः। येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति। माया तत्र स्वयं लीना भविष्यति सुपुत्रक। संयोगे मौनभावश्च समाधिः प्राप्यते जनेः। अयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सलेलिखं। भजत्वं सर्वभावेन गणेशं ब्रह्मनायक। पुत्रपौत्रादिप्रदं स्तोत्र मिदं शोकविनाशन। धनधान्य समृद्ध्यादि प्रदं भावि न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक।
भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधासुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च विमानासुरनाशकः। आकुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः। येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति। माया तत्र स्वयं लीना भविष्यति सुपुत्रक। संयोगे मौनभावश्च समाधिः प्राप्यते जनेः। अयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक। न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सलेलिखं। भजत्वं सर्वभावेन गणेशं ब्रह्मनायक। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक। भक्तिदृढकरं चैव भविष्यति न संशयः।
अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सलेलिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः
न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवतारांश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सलेलिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः परमार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि
संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवतारांश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सलेलिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्
अवतारांश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सलेलिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवतारांश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्
वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सलेलिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः
मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सले लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशन धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः
एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सले लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशन धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः
मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांसा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सले लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशन धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः
महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लम्बोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्मसुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सलेलिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशन धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः
मोहासुरस्य शत्रुर्वै आकुवाहनगः स्मृतः। गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधासुरनिबर्हणः। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च विमानासुरनाशकः। आकुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः। येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः। स्वानन्दवासकारी स गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति। माया तत्र स्वयं लीना भविष्यति सुपुत्रक। संयोगे मौनभावश्च समाधिः प्राप्यते जनेः। अयोगे गणराजस्य भजने नैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्तिः समाख्याता योगरूपा जनः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सले लिखं। भजत्वं सर्वभावेन गणेशं ब्रह्मनायक। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक। भक्तिदृढकरं चैव भविष्यति न संशयः। अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिनां ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै
आकुवाहनगः स्मृतः गजाननः स विज्ञेयः सांख्येभ्यः सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः लंबोदरावतारो वै क्रोधासुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारश्च शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावतारश्च विमानासुरनाशकः आकुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकाः येषां भजनमात्रेण स्वस्वब्रह्म प्रधारकाः स्वानन्दवासकारी स गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्च अष्टौ विघ्नरणाः स्मृतः स्वानन्दभजनेनैव लीलास्तत्र भवन्ति माया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावश्च समाधिः प्राप्यते जनेः अयोगे गणराजस्य भजने नैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानो ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनः कृता नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक न योगात्मपरं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सले लिखं भजत्वं सर्वभावेन गणेशं ब्रह्मनायक पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशन धनधान्यसमृद्ध्यादि प्रदं भावि न संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायक भक्तिदृढकरं चैव भविष्यति न संशयः।